विश्वते लक्ष्मी स्वत्नो होरात्रे बानशेभ्य ऊर्धं जिगाद भेषज षण अस्तपद शुष्पे तुंजोरा वृणीमहे गातुम यज्ञा दैवी स्वस्तिरस्त न चित्रम ग्राभम महाहस्ते दक्षिणेना हिमा हिवा सोदित्सन्तो भीमं नगां वारयन्ते येतोन्विन्द्रं स्तवामीशानं वस्व स्वराजो न राधजामर्धुज अभिराधजा जगरतो आ नो भरदक्षिण्याम् च वेदः इन्द्रयनुष्ठराजं ब्रह्मणां ब्रह्मणश्वत न शृण्वन्नो दिभिदनुमर्पयामिष्टवाघं स्वस्तनोभिः विषये यदायुः स्वस्ति न इन्द्रमः सर्वभूतदमनाय नमो

അന്ത പാർവതീവദേഹാദേവ